नियतिकृत नियम रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। गतदिने उत्प्रेक्षालङ्कारस्य विषये विचारः कृतः। उत्प्रेक्षायाः उदाहरणद्वयं प्रदर्शितं। तत्र उन्मेषं जो मम न सहते इत्यादि पद्यं प्रथमम् उदाहरणं दत्तम्। अत्र नायिकायाः स्वाभाविकी नायिकायाः चरणयोः या स्वाभाविकी पद्मशोभा वर्तते, स्वाभाविकी जा पादशोभा अस्ति, सा स्वाभाविकी पादशोभा हर्ष हेतुक पाद पतन विषयीभूत पद्मशोभा रूपेण संभाविता अस्ति। द्वितीयम् उदाहरणं लिम्पतीव तमोङ्गानि इति दत्तं। यत्र तमः कर्तृके अंग कर्म के व्यापने लेपनस्य संभावना कृता। एवं तमः कर्तृके अधः प्रसरणे नभः कर्तृक अंजन कर्मक वर्षणस्य संभावना कृता अस्ति। एतद् विषये गतदिने चर्चा समजनी। अद्य क्रमः वर्तते ससन्देहालङ्कारस्य। अयम् अलङ्कारः संदेहेन सह वर्तते, अतः ससन्देहः उच्यते। ससन्देह शब्दे तेन सहेति तुल्ययोगे इति सूत्रेण बहुव्रीहिः समासः। ससन्देहः अलङ्कारः एव अन्यत्र ग्रन्थेषु सन्देहः, संशयः इति नाम्नापि ज्ञायते। तत्र सन्देहः संशयः इति अलङ्कार परत्वेन प्रयुक्तः यह संदेह शब्दः, यह संशय शब्दः तत्र अर्ष आदित्वात् अच प्रत्ययः मत्वर्थीयः स्वीकर्तव्यः।
संशयः अलंकारः अर्थात संशयः अस्ति अस्मिन् इति संशयः अथवा संदेहः अस्ति अस्मिन् इति संदेहः। तो संदेह इति शब्दः अलंकार परत्वेन प्रयुज्यमानः अर्ष आदि अजन्तः वर्तते। मम्मटेन अत्र ससंदेह शब्दः प्रयुक्तः। ससंदेहस्तु भेदोक्तौ तदनुक्तौ च संशयः। अत्र ससंदेहः इति लक्ष्य निर्देशः वर्तते। ससंदेहः उच्यते असौ अलंकारः। तर्हि ससंदेहः अलंकारः कः? उद्देश्यदलम् अस्ति संशयः। संशयः ससंदेहः उच्यते। अत्र पूर्वसूत्रात् प्रकृतस्य समेन इत्यस्य अनुवृत्तिः भवति। अतः प्रकृतस्य समेन सह संशयः यः वर्तते, प्रकृते उपमेये उपमानस्य यः संशयः स संशयः ससंदेहः अलंकारः उच्यते। प्रकृतस्य समेन यत् इत्यस्य अनुवृत्त्या सिद्ध्यति यत् उपमेये उपमानस्य यः संदेहः असौ संदेहः अलंकारत्वेन गृहीतः अस्ति। उपमानोपमेययोः सादृश्यं प्रसिद्धं वर्तते। अतः संशयस्य मूलं यत्र सादृश्यं भवति, तो सादृश्य हेतुकः यः संशयः असौ एव ससंदेहालंकारः स्वीकृतः। संशयस्य विविधानि कारणानि दर्शने प्रतिपादितानि सन्ति, किन्तु सादृश्य हेतुकः एव संशयः अलंकारत्वेन गणितः वर्तते। अत्र काव्यालंकाराः विवेच्यन्ते। अतः अलंकारः इति अकथितम् अपि पदम् अनुवर्तते। तेन यह अलंकारः नास्ति यथा लोके सादृश्य मूलकः यह संशयः स्थाणुः वा पुरुषो वा, तो अत्रापि सादृश्य मूलकः एव संशयः, किन्तु अत्र प्रतिभा विषयत्वा भावेन चमत्कारा भावेन
अलंकारत्वं तस्य न स्वीक्रियते। स्थाणुर्वा पुरुषः वा इति यद्यपि सादृश्यमूलकः संशयः संदेहः तर्हि नानाकोट्यवगाहिनी बुद्धिः नानाकोट्यवगाहि ज्ञानं यत् भवति विरुद्ध नानाकोट्यवगाहि ज्ञानम् एव संशयः उच्यते। संशय इति कथनेन उत्प्रेक्षायाम् अतिव्याप्तिः न भवति, तत्र हि उत्कटैककोटिकः संशयः भवति। अत्र तु समानकोटिकः संशयः भवति। एवं अस्य अलंकारस्य लक्षणं पर्यवसन्नं भवति यत् उपमेये सादृश्य हेतुकः उपमान संशयः यह वर्तते चमत्कारी ससंदेहालंकारः। अस्यैव लक्षणस्य परिष्कृतं रूपं रसगंगाधरे उक्तम् अस्ति। सादृश्यमूला भासमान विरोधका समबला नानाकोट्यवगाहिनी धी रमणीया ससंदेहालंकृतिः। एवं पंडितराजेन काव्यप्रकाशस्य ससंदेहलक्षणं परिष्कृतम्। संशये रमणीयत्वं सादृश्यमूलत्वं च अलंकारत्वाय अनिवार्यं वर्तते। एष ससंदेहः अलंकारः क्वचित् भेदस्य उक्तो भवति, क्वचित् तस्य भेदस्य अनुक्तो अपि भवति। यत्र उपमेये उपमानस्य संदेहः वर्ण्यते तत्र कुत्रचित् एवं भवति भेदः अपि उक्तः भवति, कुत्रचित् तो भेदस्य अनुक्तिः भवति। एवं भेदोक्तौ तदनुक्तौ च यः संशयः ससंदेहालंकारः। तत्र उदाहरणं दीयते। अयं मार्तण्डः किं स खलु तुर्गैः सप्तभिरितः कृशानुः किं सर्वाः प्रसरति दिशो नैष नियतम् कृतान्तः किं साक्षात् महिष वहनोऽसाविति चिरं समालोक्याजौ त्वां विदधति विकल्पान् प्रतिभटाः। अत्र युद्धे विद्यमानस्य
कस्यचन शूरस्य राज्ञः वर्णनं वर्तते। तत्र अस्ति प्रतिभटाः ये सन्ति, शत्रवः ये सन्ति, ते विदधति कुर्वन्ति। किं कुर्वन्ति? तो विकल्पान् कुर्वन्ति, विविधाः कल्पनाः कुर्वन्ति, विविधान् संशयान् कुर्वन्ति। किं कृत्वा? तो समालोक्य सम्यक् रूपेण दृष्ट्वा त्वां राजानं कश्चित् कविः राजानम् उपश्लोकयति, स्तौति यत् हे राजन्, प्रतिभटाः शत्रवः आजौ युद्धे। आजि शब्दः युद्धस्य बोधकः। तो आजौ युद्धे समालोक्य विकल्पान् विदधति, संशयान् कुर्वन्ति। एवं अत्र राजानं दृष्ट्वा शत्रुषु जायमानानां संशयानां वर्णनं वर्तते। तत्र के संशयाः इति संशयस्य आकारं प्रतिपादयति। अयं मार्तण्डः किम् इति विकल्पान् विदधति। प्रतिभटाः आजौ त्वां समालोक्य अयं मार्तण्डः किम् इति विकल्पान् कुर्वन्ति। अयम् इति पदेन बोध्यः यः वर्तते अत्र वर्णनीयः राजा। तत्र राजत्वं तु अस्त्येव, एवं मार्तण्डत्वम् अपि तत्र संशयस्य विषयी क्रियते। अयं राजा अस्ति अथवा सूर्यः वर्तते। अत्र राजनि मार्तण्डे च समानः धर्मः विवक्षितः वर्तते, प्रतापः। यथा प्रतापवान् सूर्यः तथा प्रतापवान् राजा अस्ति। प्रतापेन यथा सूर्यः दुर्निरीक्ष्यः भवति, दुःखेन द्रष्टुं शक्यते, तर्हि यथा सूर्यं सर्वे दुःखेन द्रष्टुं प्रभवन्ति, तथैव शत्रवः एनं राजानं दुःखेन पश्यन्ति, भीत्या एनं सम्यक् रूपेण न पश्यन्ति। एवं प्रतापवत्वात् राजनि मार्तण्डे सूर्ये च दुर्निरीक्षत्वादि दुर्दृश्यत्वादि रूपः धर्मः वर्तते, समानः। तत्
प्रयुक्तम अत्र साधर्म्यम अस्ति तर्हि संशयस्य अत्र हेतुः अस्ति सादृश्यम। तो सादृश्य हेतुकः अयं संशयः। एतादृशः संशयः लोके न दृश्यते, काव्ये एव प्रतिभया निर्मितः वर्तते एष संशयः। अतः प्रतिभा विषयत्वेन अलंकारत्वम् अस्य अस्ति। तो अयं मार्तण्डः किम् इति संशयस्य आकारः। किन्तु पश्चात् संशयस्य निराकरणं भवति। प्रतिभटाः ये सन्ति ते पश्यन्ति यत् सूर्यः सप्तभिः अश्वैः युक्तः अस्ति। अयं तु राजा असंख्यैः तुरगैः अश्वैः युक्तः वर्तते। एवं यह उपमानगतः यह धर्मः वर्तते सप्तभिः तुरगैः इतत्वं सप्ततुरगवत्वं यत् वर्तते उपमान धर्मः तद्वशात् अत्र निश्चयः जातः कि नहीं अयं मार्तण्डः नास्ति, अयं राजा एव वर्तते। यतः सूर्यः सप्ताश्वः अयं तु असंख्याश्वः वर्तते। पुनः कृशानुः किमेष राजा कृशानुः वर्तते, अग्निः वर्तते। अग्निवत् प्रतापशीलत्वेन दुराधर्षत्वेन अत्र संशयः भवति कि अयं किं कृशानुः एवं अत्र राजनी राजत्व कृशानुत्व विषया नानाकोट्यवगाहिनी बुद्धि संशय रूपा अत्र जायते। अतः संशयः वर्तते दुराधर्षत्वं दाहकत्वं तो नाशकत्वम् इत्यादयः धर्माः साधारणाः सन्ति। तर्हि संशयः जातः, किन्तु पुनः निर्णयः क्रियते सर्वाः आशाः नियतं न प्रसरति। यः अग्नि भवति असौ अग्निः सर्वासु दिक्षु न प्रसरति। यस्यां दिशि वातः भवति तस्यां दिशि एव वह्नेः प्रसारः भवति। किन्तु अयं राजा तु सर्वासु दिक्षु प्रसरति, अतः अयं प्रसरति, अतः अयं कृशानुः नास्ति इति निर्णयः भवति।
अथवा एवमपि व्याख्यानं भवितुम् अर्हति यत् अग्निः सर्वासु दिक्षु प्रसरति, अयं तु यत्र शत्रवः सन्ति तामेव दिशं प्रति प्रसरति गच्छति। अतः सर्वदिक् प्रसाराभावात् अयं कृशानुः नास्ति। पुनः कृतान्तः किं साक्षात् अथवा अयं राजा किं साक्षात् कृतान्तः यमराजः वर्तते, मृत्युः वर्तते। अत्र राजनि राजत्वस्य कृतान्तत्वस्य च संशयः भवति। एकस्मिन् राजरूपे धर्मिणि विरुद्धयोः राजत्व कृतान्तत्व धर्मयोः ज्ञानं भवति। अत्र संशयस्य कारणं नाशकत्वं वर्तते, सकलहन्त्रित्वं वर्तते। यथा यमराजः सर्वान् हन्ति तथा अयं राजा अपि सर्वान् युद्धे हन्ति। अतः सकल हन्त्रित्व साम्येन अत्र संशयः जातः। तर्हि सादृश्यमूलकत्वं संशयस्य वर्तते। तो संशयः जातः। पुनः उपमानगतः यः वर्तते, महिष उपमानभूतः पदार्थः यत्र कृतान्तः स महिषवहनः भवति। महिषः वाहनं यस्य भवति, अयं तु राजा महिषवहनः नास्ति। तो महिषवहनत्वम् उपमाने धर्मविशेषः वर्तते, उपमाने एव स तिष्ठति, तस्मान् निश्चयः जायते। एवं अत्र त्रयः संशयाः वर्णिताः सन्ति। प्रकृते राजनि मार्तण्डत्वस्य कृशानुत्वस्य एवं कृतान्तत्वस्य यमराजत्वस्य संशया एते त्रयः संशयाः वर्णिताः। संशयस्य हेतुः सादृश्यं वर्तते। राजा वर्तते प्रकृतः उपमेयभूतः, मार्तण्ड कृशानु कृतान्ताः उपमानभूताः सन्ति। अत्र भेदस्य उक्तिः कृतः। पूर्वं तु भेदः संशयदशायां भेदः स्पष्टतया न आसीत्, किन्तु अत्र तुर्गैः सप्तभिरितः प्रसरति दिशो नैषनीयतम् असौ महिषवहनः इति कथनेन अत्र राज्ञः मार्तण्डात् कृशानोः कृतान्ताच्च भेदः उक्तः। अतः भेदोक्तौ उदाहरणम् इदं वर्तते। अत्र काव्यप्रकाशकारः
अग्रे वदति भेदोक्तौ इति यदुक्तम् अनेन प्रतीयते यत् मध्ये निश्चयः भवति पुनः अन्ते निश्चयः यत्र वर्ण्यते तो निश्चय गर्भः यथा अयं संशयः तथा निश्चयान्तोऽपि भवति। पूर्वस्मिन् पद्ये अयं मार्तण्डः इत्यत्र पद्ये पूर्वं संशयः जातः मध्ये निश्चयः जातः कि नहीं अयं राजा एव वर्तते मार्तण्डः नास्ति। तर्हि पुनः संशयः कृशानो हो जाता है, पुनः निश्चयः जाता है नहीं नहीं अयं राजा वर्तते कृशानुः नास्ति। तथैव पुनः कृतान्तस्य संशयः जाता है, पुनः महिष बहनत्वेन निर्णयः जातः। एवं अत्र गर्भे निश्चयः वर्तते, मध्ये निश्चयः वर्णितः वर्तते, तस्मात् अयं संशयः निश्चय गर्भः वर्तते। एवं निश्चय गर्भवत् निश्चयान्तोऽपि संदेहः स्वीकृतः भवति यत्र अन्ते निश्चयः एव वर्णितः भवति। तत् तस्य उदाहरणं दीयते यथा इन्दुः किं क्व कलङ्कः सरसिजमेतत् किमम्बु कुत्र गतं ललित विलास वचनैः मुखमिति हरिणाक्षि निश्चितं परतः। अत्र कश्चन नायकः नायिकाम् उपश्लोकयति कि हे हरिणाक्षि, हरिणस्य मृगस्य अक्षिणी इव नेत्रे इव नेत्रे यस्याः सा हरिणाक्षी तत्संबुद्धौ हे हरिणाक्षी हे मृगनयने परतः पश्चात निश्चितम् तव यत् मुखं वर्तते तव मुखे संशयः भवति। संशयः मम जातः कि इन्दुः किं तव इदं मुखं किम इन्दुः वर्तते चन्द्रः वर्तते। अत्र मुखरूपे उपमेये इन्दुरूपस्य उपमानस्य इन्दुत्वस्य चन्द्रत्वस्य अत्र संशयः वर्णितः वर्तते। संशयस्य कारणम् आह्लादकत्वादिरूपः साधारणधर्मः अस्ति। अतः सादृश्यमूलः अयं संशयः। मुखं वा इन्दुः वा इति संशयाकारः। एतादृशः संशयः लोके न भवति। कस्याश्चित् मुखं दृष्ट्वा कस्यचिदपि आत्मनि वास्तवः एतादृशः संशयः न जायते। अत्र एष संशयः प्रतिभया उत्थितः कल्पितः भवति। अतः अलङ्कारत्वं
अस्ति, तो किम इंदुः तव मुखम किम इंदुः इति संशयः अभवत्। तदनन्तरं निश्चयः क्रियते क्व कलङ्कः। यदि तव मुखम इंदुः अस्ति तर्हि तव मुखे तु कलङ्कः नास्ति, तो कलङ्काभावात् तव मुखम इंदुः नास्ति इति निश्चयः जातः। क्व कलङ्कः, तो कलङ्काभावः उपमेयगतः धर्मः वर्तते, तस्य कथनात् तस्य भानात् संशयः निवृत्तः। पुनः एतत् किं सरसिजं वर्तते, इदं किं मुखं कमलं वर्तते, तर्हि अत्र सरसिजत्वस्य संशयः मुखे वर्णितः। सरसिज मुखयोः मुखसरसिजयोः सादृश्यं प्रसिद्धं वर्तते, अतः सौरभादिवत्वेन रक्तत्वादिगुणेन सादृश्यम् अस्ति, अतः अत्रापि सादृश्यमूलकः अयं संशयः अस्ति। तर्हि पुनः उपमेये जलधर्मस्य अभावः, जलस्य अभावः यदा ज्ञायते तदा निर्णयः क्रियते नहीं नहीं तव मुखम सरसिजं नास्ति कमलं नास्ति जलाभावात्। सरसिजं तु जले तिष्ठति, तो सरसिजमेतत् किम, तो अम्बु कुत्र गतम, तो जलम कुत्र गतम, अर्थात जलम अत्र नास्ति, जल संबंधा भावः वर्तते, अतः निश्चयः भवति। तर्हि पुनः क्रियते इदं मुखं वर्तते इति कथं निश्चितं भवति, तो ललित विलास वचनैः मुखमिति निश्चितं परतः, कि तव मुखे ललितानि विलासयुक्तानि वचनानि सन्ति, तो ललित विलास वचनैः मुखम इति निश्चितम्। अत्र एवमपि कल्पना कर्तुं शक्यते कि दूरात् कश्चित् पश्यति, तर्हि तस्याः हरिणाक्ष्याः मुखे चन्द्रस्य संशयः भवति, पुनः सरसिजस्य संशयः भवति, पुनः ललित विलास वचनानि यदि श्रूयन्ते तदा ज्ञायते अयं पदार्थः मुखं वर्तते इति। अत्र निश्चितं परतः इति निश्चित इति कथनेन निश्चयान्तः अयं ससन्देहः वर्तते, तो निश्चयान्तस्य उदाहरणम् अलंकार सार संग्रहस्य कर्ता उद्भटः उक्तवान् यत् निश्चयान्तः संशयः चमत्कारी न भवति, यतो हि तत्र निश्चयः वाच्यः वर्तते, वाच्यः भवति,
यथा अत्रैव निश्चितं परतः इति उक्तम्। तो यदा निश्चयः प्रतीयमानः भवति तदैव संदेहः अलंकारत्वेन मंतुं शक्यते। किंतु यत्र अन्ते निश्चयः एव जायते तर्हि तत्र संशयः बाधितः भवति, तर्हि संशये चमत्कारः न भवति। अतः निश्चयान्तरूपः भेदः न स्वीकृतः भट्टोद्भटेन। यत्र निश्चयः वाच्यः तत्र न चमत्कारः, अतः अलंकारता तस्य न स्वीकरणीया इति भट्टोद्भटस्य मतं वर्तते। तत् आलोचयति मम्मटः। किंतु निश्चय गर्भ इव नात्र निश्चयः प्रतीयमानः। निश्चय गर्भ संशयः यथा वर्तते अयं मार्तण्डः किम् इत्यादौ, तो निश्चयः मध्ये प्रतीयमानः भवति। निश्चितीति शब्देन उक्तः नास्ति, अतः तत्र अलंकारता अस्ति संशयस्य। किंतु अत्र इंदुः किं क्व कलंकः, अत्र निश्चयः प्रतीयमानः नास्ति, निश्चितम् इति शब्देन वाच्यः वर्तते। अतः अत्र अलंकारता नास्ति। तस्मात् कारणात् अयं निश्चयान्तरूपः यः भेदः स उपेक्षितः भट्टोद्भट्टेन उपेक्षितः वर्तते। किंतु मम्मटः स्वीकरोति। निश्चयः प्रतीयमानः भवेत् अथवा निश्चयः वाच्यः भवेत्, संशयस्य चमत्कारिता तु अत्र अनुभूयते एव। अतः निश्चयान्तोपि भेदः भवति। क्वचन उपमाननिष्ठ भेदक धर्मस्य कथनं भवति, क्वचन उपमेयनिष्ठ भेदक धर्मस्य कथनं भवति। अतः भेदक धर्मस्य कथनेन निश्चयः निश्चित इति पदेन क्वचन वाच्यो भवतु अथवा प्रतीयमानो भवतु, अत्र न कश्चन आग्रहः इति मम्मटस्य अभिप्रायः। अन्ते तदनुक्तौ यथा यत्र भेदः न उच्यते स अनुक्त भेदः संशयः इति उदाहरति। विक्रमोर्वशीये प्रथमे अंके श्लोकोऽयं वर्तते। अस्याः सर्गविधौ प्रजापतिरभूत् चन्द्रोऽनुकान्तिप्रदः श्रृंगारैकरसः स्वयं नु मदनो मासो न पुष्पाकरः वेदाभ्यासजडः कथं नु विषय व्यावृत्तकौतूहलो निर्मातुं प्रभवेन्मनोहरमिदं रूपं पुराणो मुनिः। अत्र ऊर्वश्याः
वर्णनम विधीयते कि अस्याह उर्वश्याह निर्माता कः प्रजापतिः अस्ति। सर्वेषां निर्माता प्रजापतिः प्रसिद्धः ब्रह्मा प्रसिद्धः वर्तते, किन्तु अत्र संशयः क्रियते यत् उर्वश्याः निर्माता प्रजापतिः कः अस्ति। तो वास्तविकः यः प्रजापतिः वर्तते तत्र संशयः क्रियते कि अस्याः प्रजापतिः कान्तिप्रदः चन्द्रः अभूत्। कान्तिप्रदः चन्द्रः किम् अस्याः उर्वश्याः निर्माता वर्तते। अत्र वास्तव प्रजापतौ चन्द्रत्वस्य संशयः क्रियते। किम् अस्याः निर्माता यः प्रजापतिः स चन्द्रः वर्तते अथवा स एव प्रजापतिः वर्तते यः सर्वेषां निर्माता वर्तते। अत्र साधारण धर्मः वर्तते कान्तिप्रदत्वम्। चन्द्रः यदि प्रजापतिः भवति तत् चन्द्रः स्वनिष्ठां कान्तिं प्रयच्छति तस्याः मुखे, और एवं कान्तिप्रदत्वं वस्तुतः वास्तविक प्रजापतौ स्वीक्रियते एव। अत्र वास्तव प्रजापतौ चन्द्रत्वस्य संशयः कृतः अस्ति। पुनः उच्यते अथवा मदनः प्रजापतिः अभूत्। कामदेवः यः वर्तते असौ एव तु अस्याः सर्गविधौ प्रजापतिः अभूत्। कीदृशः मदनः कामः, तो श्रृंगारैकरसः। श्रृंगारः एव एकः मुख्यभूतः रसः यस्य सः श्रृंगारैकरसः मदनः प्रजापतिः अस्ति, सृष्टिकर्ता वर्तते। अथवा अस्याः अंगेषु मार्दवम् सौरभादि वर्तते, अतः पुष्पाकरः यः मासः वर्तते वसन्तः स एव प्रजापतिः वर्तते। सामान्यः प्रजापतिः तु वस्तुतः न भवितुम् अर्हति कि असौ यः वास्तवः प्रजापतिः वर्तते स वेदाभ्यास जडः अस्ति। एवं विषयव्यावृत्त कौतूहलः विषयेभ्यः तस्य कौतूहलं व्यावृत्तं वर्तते। अतः स पुराणः यः वर्तते मुनिः ब्रह्मा स ब्रह्मा इदं मनोहरं रूपं निर्मातुं कथं प्रभवेत्। अस्य पद्यस्य अयम् अभिप्रायः। अत्र प्रजापति रूपे धर्मिणी चन्द्रत्वस्य एवं मदनत्वस्य पुष्पाकर मासत्वस्य च विरुद्ध नाना
कोटिकः संशयः वर्तते। अत्र भेदस्य उक्तिः नास्ति कि नहीं नहीं चंद्रः नास्ति अन्यः कश्चिदस्ति इति भेदोक्तिः अत्र न वर्तते। एवमिह ससंदेहः अलङ्कारः असौ ससंदेहः अलङ्कारः त्रिविधः मम्मटेन स्वीकृतः। निश्चय गर्भः, निश्चयान्तः और पुनश्च यत्र भेदः न स्वीक्रियते। कारिकायां भेदोक्तौ इति यदुक्तम् और पुनः तदनुक्तौ उक्तम् अनेन पूर्वं तु भेदोक्ति विशिष्टा भेदानुक्ति विशिष्टा एषा ससंदेहालंकृतिः भवति इति प्रतीयते। और भेदोक्ति विशिष्टा या वर्तते एषा अलंकृतिः भेदोक्ति विशिष्टः ससंदेहः यः वर्तते स द्विविधः एवं वक्तुं शक्यते। एवं अद्य ससंदेहालंकारस्य विषये किंचित यथा बुद्धिबलम् उक्तम्। अद्य एतावदेव उक्त्वा विरम्यते।